श्रीबटुकभैरवस्तोत्रम् भैरवध्यानम् वन्दे बालम् अस्फटिकसदृशं कुन्तलोल्लासिवक्त्रम् दिव्याकल्पैर्नवमणिमयी किङ्करीनूपुराढ्ये दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रम् हस्ताब्जाभ्यां पटुकमनिशं शूलदण्डो दधानम्। मूलस्तोत्र ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रः पालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसाशी खर्पराशि स्मरान्तकृत रक्तपः पानपः सिद्धः सिद्धितः सिद्धिसेविताः कंकालः कालः शमनः काला काष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अविरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रो ज्वलन्नेत्रस्त्रिः शिखी च त्रिलोकभृत त्रिवृत्त तनयोडिम्बः शान्तः शान्तजनप्रिया बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगंबरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तितः शुद्धः शङ्करः प्रियबान्धवः अष्टमूर्तिर्निधिश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः खडाधारः सर्पयुक्तः शिखीशखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् जिरिम्भणो मोहनास्तम्भी मारणः क्षोभणस्तथा शुद्ध नीलाञ्जनप्रख्य देहः मुण्डविभूषणः बलि भुग्बलि भुट्नाथो वालो वातपराक्रमः सर्वापततारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिः कान्तः कामिनी वस कृतस्वसी जगदरक्षा करोऽनन्तो मायामन्त्रो सधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरिति वही। श्रीबटुकभैरवस्तोत्रम् श्रीबटुकभैरव अर्पणमस्तु। पूरा वीडियो देखने और सुनने के लिए धन्यवाद।